बंधूंनो भगिनींनो आणि मित्रांनो मी रवींद्र चौधरी आपण सर्वांना अभिवादन करीत आहे आज आपण श्री दुर्गा सप्तशतीमधील पाचव्या अध्यायाच्या पठणास प्रारंभ करीत आहोत हरी ही ओम अथ श्री दुर्गा सप्तशती अथ पंचमोध्याय ओम नमशंडिकाय अथ विनियोगः ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुपच्छन्दः भीमाशक्ति भ्रामरीबीजं सूर्यस्तत्त्वं सामवेदस्वरूपम् महासरस्वतीप्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः अथ ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकं हस्ताभियैर्दधतीं घनान्तविलसच्छितांशु तुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगताम् आधारभूताम् महापूर्वामत्र सरस्वतीमनुभजे शुम्भादैत्यार्दिनीम् ॐ नमः शण्डिकायै ॐ क्लीं ऋषिरुवाच पुराशुम्भनिशुम्भाभ्यां सुराभ्याम् शचीपते त्रैलोक्यं यज्ञभागाश्च ऋतामद्बलाश्रयात् तावेव सूर्यतां तद्वदधिकारं तथैन्दवं कौबेर्मसंयाम्यं चक्राते वरुणस्य च तावेव चक्रतु चक्रतुवनिकर्म च ततो देवा विनिर्धूता भृष्टराज्या पराजिताः हृताधिकारास्त्रीदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्य पराजिताम् तयास्माकं वरो दत्तो यथापुस्मृता केला, भवतां नाशयिष्यामि तत्क्षणपरमात्मपदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्रतो देवीं विष्णुमायां प्रतुष्टु देवांचु ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः भद्रायै नियताः प्रणता स्मृतां रौद्रायै नमो नित्यायै दात्रै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याणै वृद्धै वृद्धैसिद्ध्यै कुर्मो नमो नमः नैरुत्यै भूताम् लक्ष्मी शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्तै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमस्तस्य नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमस्तस्य नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्रे भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृष्णमेतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः सुतासुरै पूर्व तथा सुरेन्द्रेणु दिनेषु सेविता करोतु सा न शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतं शोद्धतदैत्यतापितैरस्माभिरिषा च सुरैर्नमस्ते या च स्मृता तक्ष्णमेव हन्तिनः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिर्वाच एवं सवादि उक्तानां देवानां तत्र पार्वती स्नातुमभ्याययो तो ये जाह्नव्या नृपनन्दनम् सा ब्रवृत्तान् सुरान् सुभ्रूर्भवद्भिः सुयतेऽका शरीरकोशाद्य तस्य समुद्भूता ब्रवीच्छिवा स्तोत्रन् मम तत् क्रियते शुम्भदैत्यनिराकृतैः देवैः सम्मेतैः समरे निशुम्भेन पराजितैः शरीरकोशाध्यत्तस्य पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णाभूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिका परम् रूपम् बिभ्राणाम् सुमनोहरम् ददर्शचण्डोमुण्डश्च वृत्यौ शुम्भनिशुम्भयोः ताभ्याम् शुम्भाय चाख्यात्या अतीव सुमनोहरा काव्यास्ते श्रीमहाराज भासयन्ती हिमाचलम् नैव दुष्टं दुष्टम् केनचिदुत्तमम् ज्ञायताम् काव्यसौ देवी गृह्यतां च सुरेश्वर स्त्रीरत्नवती चार्वाङ्गी द्योतयन्ती दिश सुशा सा तुत्तिष्ठति दैत्येन्द्रिय तां भवां द्रष्टुमर्हति यानि रत्नानि मणयो गजादिनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैस्रवा हयः विमानं हंससंयुक्त मेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदा सिद्वेदः निधिरेश महापद्मः मानि तु धनेश्वरात् किञ्जल्किनीम् ददौ चाग्धीर्माला मम्लानपङ्कजाम् छत्रम् ते वारुणम् गेहे काञ्चनस्त्रावि तिष्ठति तथाऽयम् स्यन्दनवरो यः पुरासित्प्रजापतेः मृत्योरुत्क्रान्तिदानाम् हृता पाशः शबिलराज्यस्य भ्रातुस्तव परिग्रहे निशुम्भशाब्दिजाताश्च समस्ता रत्नजातयः वन्यरपि ददौ तुभ्यम् अग्निशौचे च वाससि एवं दैत्येन्द्रियरत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी, त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्मेति वच शुम्भ स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लभु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी तां ततः प्राहशलक्ष्णम् मधुरया गिरा दूत उवाच देवी दैत्येश्वरः शुम्भश्रैलोक्ये परमेश्वरः तूतोऽहं प्रेषितस्तेन त्वत्सकाशम् इहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिल दैत्यारी दे स यदाः शृणुषु तत् मम त्रैलोक्यम् अखिलम् मम देवावशानुगाः यज्ञभागानहं सर्वानुपाष्णामि पृथक् पृथक् त्रैलोक्येवरत्नानि मम वशान्शेषतः तथैव गजरत्नम् च हृत्वा देवेन्द्रवाहनम् क्षिरोदमग्नोद्भूतम् अश्वरत्नम् ममापरैः उच्चै श्रवसंसज्ञम् तत्प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूता त्वां देवी लोके मन्यामहे वयं सा त्वम् अस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भमुरुविक्रमं भज चञ्चलापाङ्गी रत्नभूतासि वयतः परमैश्वर्यमतुलं प्राप्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहताम्रज ऋषिर्वाच इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा ययेदं धार्यते जगत् दिव्योवाच सत्यमुक्तम् त्वया नात्र मिथ्या किञ्चित् त्वयोदितम् त्रैलोक्याधिपतिशुम्भो निशुम्भश्चापि तादृशः किम् यत् यत्प्रतिज्ञातम् मिथ्या तत्रियते कथम् श्रूयताम् अल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा यो मा सङ्ग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूतवाच उवाच त्वं देवी ब्रूहि ममागृतः त्रैलोक्ये कप्पुमा शुम्भनिशुम्भयोः अन्येषामपि शुम्भ सर्वे देवा न वैयुधी तिष्ठन्ति सन्मुखे देवी किं पुनः श्री त्वमेकिका इन्द्राद्यासकला देवाः सूर्येषा न संयुगे शुम्भादिनां कथं तेषा श्रीव्रयससि सन्मुखम् सा त्वं गच्छ मयैवोक्ता पार्श्वशुम्भनिशुम्बयोः केशाकर्षणनिर्धृतगौरवामागमिष्यसि दिव्य उवाच एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा स त्वम् गच्छ मय्योक्तम् ते यदेतत् सर्वमाकृत तदा चक्ष्वासुरेन्द्राय स च युक्तम् करोति तत् ओम् इति पुराणे सावर्णिके मन्वन्तरी देवी माहात्म्ये देव्या नाम पञ्चमोऽध्यायः झालेली पठन् सेवामि श्री दुर्गा मातेच्या चरणी समर्पण करतो हे दुर्गा माते माझा कंठ सुस्वर नाही आणि वाणीही शुद्ध नाही म्हणून मला क्षमा कर अपराधम क्षमस्व अपराधम क्षमस्व अपराधम मी रवींद्र चौधरी आपणा सर्वांना नम्र विनंती करतो की आपण माझ्या या व्हिडिओ चॅनलला लाईक करा शेअर करा आणि सबस्क्राईब करून लाल घंटीचे बटन दावा धन्यवाद धन्यवाद धन्यवाद